ऋषिर् ऋषिर् नाम्नां ऋषिर्नाम्नां सहस्रस्य वेदौ व्यासो वेदौ व्यासो महामुनिः ऋषिर्नाम्नां सहस्रस्य वेदौ व्यासो महामुनिः सन्दो नुष्टु तदा देवो सन्दो नुष्टु तदा देवो भगवान् देवकी सुदः भगवान् देवकी सुदः ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः सन्दो नुष्टु तदा देवो भगवान् देवकी सुदः ऋषिर्नाम्नां सहस्रस्य वेदव्यासो महामुनिः सन्दो नुष्टु तदा देवो भगवान् देवकी सुदः।